नमस्ते। ओम श्री परमात्मने नमः। अद पञ्चदशोऽध्यायः पुरुषोत्तमयोः। श्री भगवानुवाच पूर्वमूलमदशाकम् अश्वत्थं राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अदशोद्वं प्रसुतास्तस्य शाखा गुणप्रवृत्ता विषयप्रवालाम् अदस्य मूलान्यनुछन्दतानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ददोपलभ्यते नान्दो न चादीर्न च संप्रदिष्टा अस्वत्थमेनं शिविरूढमूलम् असङ्गसस्येन हृदयेन चित्वा न तत् भासयति सूर्यः। तदत्पदं तत्परिमार्गितव्यं यस्मिन् कदा न निवदन्ति भूयः तमेव साध्यं पुरुषं प्रपद्ये यद् प्रवृत्तिप्रसृता पुराणे निर्वाणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वै विमुक्ता सुखदुःखसन्नै गच्छन्ति मूढौ पदमव्ययं तत् न तत् भासयते सूर्यः न स साङ्खो न भावतः कर्त्वा न निवर्तन्ते तत्ताम परमं मम ममैवांशो जीवलोके जीवभूतस्य नाथनः मनः षष्ठानि इन्द्रियाणि प्रकृतिस्था निकर्षति शरीरं यदवाप्नोति यच्चापुत्क्रामदीश्वरः गृगीद्वैदानि संयारि वायुर्दन्द निवासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं ग्राममेव च अधिष्ठाय मनष्ठा विषयानुपसेवते उत्क्रामन्तं स्थितं वापि पुञ्जानं वा गुणान्वितं विमुदानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यदन्यो योगिनः सैनं पश्यन्यात्मन्यवस्थितः यदन्यो प्रकृतात्मानः नैनं पश्यन्त सेदसः यदा जिज्ञगतं तेजः जगत्पाशयदे किलं यच्चन्द्रमसि यच्चाप्नौ तत्तेजो वित्तिमामकं कामाविश्य च भूतानि धारयाम्यगमोजसां पुष्णामि चौषधि सर्वाः सोमो भूत्वा रसात्मनः अहं वैश्वानरो भूत्वा प्राणिनां देहमाशितः प्राणाप्राणसमायुक्तः पशाम्यन्नं च दुर्वितम् सर्वस्य साहं हृदि सन्निविष्टः मत्तस्कृतिं ज्ञानमपोहनं च वेदस्य सर्वैरगमेव वेद्यः वेदान्तकृत्येदविवेकसावम् स्वाभिमौ पुरुषौ लोके सरसाश्वरे एव च सर सर्वाणि भूतानि कूढश्चोचर उच्यते उत्तमः पुरुषोस्तन्यः परमान्मेच्युदाहृतः यो लोकत्रयमाविश्य विभक्तव्य ईश्वरः यस्माक्षरमधीतोऽहम् अक्षरादभिशोत्तमः यदोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो ध्यानानि पुरुषोत्तमम् स सर्वविद्भजति मां सर्वभारेण भारत इति उद्यतमं शास्त्रम् इति मुक्तं मया नः एतद्गर्वा बुद्धिमा
ಬಾರದ ಓಂ ತತ್ಸದಿತು ಶ್ರೀಮದ್ಭಗವದ್ಗೀತಾಸ್ತು ಉಪನಿಷತ್ಸು ಶ್ರೀ ಬ್ರಹ್ಮವಿದ್ಯಾಯ ಯೋಗಶಾಸ್ತ್ರೇ ಶ್ರೀ ಕೃಷ್ಣಾರ್ಜುನ ಸಂವಾದೇ ಪಂಚದಶೋಧ್ಯಾಯಃ ಹರಿಃ ಓಂ.